वेङ्कटेशो वासुदेवः प्रद्युम्नो अमितः विक्रमः शङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च। जनार्दन पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः। गोविन्दो गोपैकृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायणादोक्षजः। श्रीधरं पुण्डरीकाक्ष सर्वदेवोस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकारः पुरातनः। रामनादो महिर्भर्ता भूदनः पुरुषोत्तमः चोलपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः। श्रीनिधिः सर्वभूतानां भवकृद्भवनाशनः श्रीरामो रामभद्रश्च भावबन्धैर्विमोचनः। भूतवासो गिरावासः श्रीनिवासा श्रीपतिः अच्युतानन्दगोविन्दो विष्णुवेङ्कटनायकः। सर्वदेवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेव शिखामणिः। इतिदं कृतनं यस्य विष्णोऽमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विदते। राजद्वारे पठेद्धिरे सङ्ग्रामे रिपुसङ्कटे भूत सर्व पिशाचादि भयं नास्ति कदाचन। अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्येत बन्धनात्। यदादिष्टां लोके तात् प्राप्नोत्यनाशंस्याम् ऐश्वर्यराजसन्मानं भक्तिमुक्तिफलप्रदाम् विष्णुलोकैकसोपनां सर्वदुःखैकनाशनां सर्वेश्वर्यप्रदं नृणां सर्वमङ्गलकारकम्। मायत्री परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामि पुष्करिणी तीरे कल्याणब्धभूतगात्राय कामितार्थप्रदायिने श्रीमाधवेङ्कटनाथाय श्रीनिवासाय ते नमः। श्रीनिवासाय ते नमः। श्रीनिवासाय ते नमः। इति श्रीमद्ब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिमाहात्म्ये वेङ्कटेशस्तोत्रं सम्पूर्णम्। वेङ्कटेशो वासुदेवः प्रद्युम्नो अमितः विक्रमः। सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च। जनार्दन पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः। गोविन्दो गोपैः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायणादोक्षजः। श्रीधरं पुण्डरीकाक्ष सर्वदेवोस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्राकारः पुरातनः। रामनादो महिर्भर्ता भूदनः पुरुषोत्तमः शोलपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः। श्रीनिधिः सर्वभूतानां भवकृद्भवनाशनः श्रीरामो रामभद्रश्च भावबन्धैर्विमोचनः। भूतवासो गिरावासः श्रीनिवासा श्रीपतिः अच्युतानन्दगोविन्दो विष्णुवेङ्कटनायकाः। सर्वदेवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेव शिखामणिः। इतिदं कृतनं यस्य विष्णोऽमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विदते। राजद्वारे पठेद्धिरे सङ्ग्रामे रिपुसङ्कटे भूत सर्व पिशाचादि भयं नास्ति कदाचन। अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्येत बन्धनात्। यदादिष्टां लोके तात् प्राप्नोत्यनाशंस्याम् ऐश्वर्यराजसन्मानं भक्तिमुक्तिफलप्रदाम् विष्णुलोकैकसोपनां सर्वदुःखैकनाशनां सर्वेश्वर्यप्रदं नृणां सर्वमङ्गलकारकम्।